इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधि झाः। अथ वार्ताः। भारतीय ऋतु विज्ञान विभागानुसारेण बिपरजॉय इत्येषः झंझावातः सौराष्ट्र कच्छ क्षेत्रयोः नैकेषु जनपदेषु सम्प्राप्तः। सम्प्रति इत्येतस्य झंझावातस्य दक्षिण राजस्थानं प्रति प्रापणस्य संभावना वर्तते। झंझावातेन एतेन कच्छ बनासकांठा उत्तरी गुजरातं च समेत्य नैकेषु स्थलेषु भीषण वर्षणं प्रवर्तितम्। आपत प्रबंधन निदेशकः आलोक पाण्डेयः विज्ञापितवान् यत् एतस्य झंझावातस्य अधिकतमा गति कच्छ क्षेत्रे अशीत्युत्तरैकशतं किलोमीटर मिता प्रतिहोरा वर्तते। अथ न्यूनतमा सामान्या गतिः 870 किलोमीटर मिता प्रतिहोरा वर्तते। आलोक पाण्डेयः विज्ञापितवान् यत् कच्छ सौराष्ट्रयोः नैकेषु स्थलेषु विद्युत् स्तम्भाः वृक्षाः च झंझावातेन पतिताः। साम्प्रतं यावत् कुत्रापि मृत्योः सूचना न सम्प्राप्ता। अद्य प्रशासनेन झंझावातीय दुष्प्रभावानाम् आकलनं करिष्यते। एतदन्तरं गुजरातस्य मुख्यमंत्री भूपेन्द्र पटेलः प्रधानमन्त्रिणं नरेन्द्र मोदिनं सम्पूर्णां सूचनां प्रतिपादितवान्। मापन यन्त्र विभागेन अद्य राजस्थानस्य नैकेषु जनपदेषु भीषण वर्षणस्य संचेतना प्रकटिता। बिपरजॉय इत्येतस्य झंझावातस्य कारणेन नैकेषु जनपदेषु अद्य श्वः च भीषण वर्षा भविष्यति इति कथितम्। जयपुरस्थेन विभागानुसारेण राजस्थानस्य बाडमेर जालौर जनपदयोः कृते भीषण वर्षणस्य गभीरायां श्रेण्यां संचेतना प्रकटिता। राष्ट्रपतिः द्रौपदी मुर्मूः हैदराबादस्य द्विदिवसात्मिकायां यात्रायां गमिष्यति। जून मासस्य 17 दिनांके राष्ट्रपतिः दुंडीगल स्थले वायुसेना अकादम्या संयुक्त स्नातक परेड इत्यस्य समीक्षां विधास्यति। अस्मिन् वर्षस्य अन्ते भवितव्यस्य राज्य विधानसभा निर्वाचनस्य सज्जतायाः समीक्षां कर्तुं भारतस्य निर्वाचनायोगस्य दलं द्विदिवसीय यात्रायां जयपुरनगरे अस्ति। गतदिने आयोगस्यास्य दलस्य राज्यस्य सर्वैः जनपद दण्डाधिकारिभिः आरक्षक अधीक्षकैः सह उपवेशनम् अजायत। अद्य विभिन्न अधिकारिभिः सह उपवेशनं भविष्यति। गतदिने हैदराबाद नगरे G20 समूह देशानां कृषि मन्त्रीणां उपवेशनं समारब्धम्। G20 सदस्य देशानां मन्त्रिणः विभिन्नानां शोध विकास संस्थानां प्रमुखाः 200 अधिकाः प्रतिनिधयः च अस्मिन् सत्रे भागं गृहीतवन्तः। कृषि कृषक कल्याण राज्य मन्त्री कैलाश चौधरी इत्यनेन भारतस्य कृषि प्रौद्योगिकी प्रदर्शन्याः औपचारिकोद्घाटनं कृतम्। आधिकारिक वार्ताहरैः सह संवादं कुर्वन् चौधरी महोदयः अवदत् यत् प्रवर्धमाना आधुनिक प्रौद्योगिकी कृषकेभ्यः महती सहायिका भविष्यति। सः अवदत् यत् ड्रोन प्रभृति उन्नत प्रौद्योगिकी समधिकं कृषिकार्यं विधातुं कृषकेभ्यः साहाय्यं प्रदास्यति। चेन्नई नगरे समायोज्यमानायां स्क्वैश विश्व चषक प्रतिस्पर्धायां भारतं प्रथमं वारं विश्व चषक प्रतिस्पर्धायाः उपनिर्णायक चक्रं प्राविशत्। गतदिने समायोजिते द्वन्द्वे पूल बी श्रेण्यां भारतेन जापान दलं 3-1 इत्यन्तरालेन पराभूय प्रतिस्पर्धायाः उपनिर्णायक चक्रे स्थानं समधिगतम्। प्रतिस्पर्धायां भारतेन प्रथमे द्वन्द्वे जापानं द्वितीय द्वन्द्वे सतोमी वातानेब इत्येतं पराभूय उपनिर्णायक चक्रं प्राविशत् इति वार्ताः।